हरिः ओम् हरिः ओम् हरिः ओम् शुभ संध्या शुभ संध्या शुभ संध्या भवत्याः नाम किम् मम नाम पद्मप्रिया भवतः नाम किम् मम नाम श्रीरामः सम्यक् किमर्थं डेट्रायिट् नगरम् आगच्छति मम सहोदरस्य पुत्रः उपनयनमस्ति इदानीं डेट्रायिट् नगरे आगच्छामि सः सा का ओ सा मम अनुजा ओ भवत्याः नाम किं मम नाम सुधा मम नाम किं मम नाम किं मम नाम पद्मप्रिया ओ कुटुम्बेन सह अत्र आगच्छति वा आम् कुटुम्बेन सह आगच्छति ओ सम्यक् तव कुटुम्बे के के सन्ति मम कुटुम्बे मम पत्नी मम एक पुत्री एक पुत्रः अस्ति सह कुटुम्बे के के सन्ति ओ मम कुटुम्बे सह मम पतिः नमस्कारः नमस्कारः वदतु मम नाम श्रीरामः पुत्रः पुत्री वा मया एकः पुत्रः एव अस्ति भवती कति पुत्राः सन्ति मया द्वौ पुत्रौ सन्ति सम्यक् सम्यक् भवान् कति पुत्राः सन्ति एकः पुत्रः एका पुत्री अस्ति मम पुत्रः जार्जियानगरे विद्यालये पठति मम पुत्री जार्जियानगरे विश्वविद्यालये पठति बहु सम्यक् तव पुत्रौ किं कृतः मम ज्येष्ठपुत्रः ओहायो स्टेट् विद्यालये पठति मम कनिष्ठकुमारः मट्यावाली हैस्कूल् विद्यालये पठति बहु सम्यक् भवान् किं करोमि अहं स्टीफम् कार्यालये कार्यं करोमि भवान् अट्लाण्टानगरे कार्यं करोति वा आम् अहं जार्जिया राज्ये अधिकारी अस्मि अस्तु भगिनी किं करोति अहम् इदानीम् अत्र उत्तिष्ठामि सारि क्षम्यताम् अत्र उपविशामि सम्यक् बहु सन्तोषः अस्ति खलु